नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययन्तम् उमापतिं लोकगुरु नमामि दारिद्र्यविदारणन्तं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यक्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं शिरसा नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि विश्वसहितेरतं तं नमामि रूपापि बहुनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपिति नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरस्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि जादीश पुरन्दरादिसुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानामीक्षार्थमक्षित्रितय ऐच्छदक्